अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। सत्यनाम प्रवक्ष्यामि शृणुष्व कमलानने, यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी, आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी, पिनाकधारिणी चित्रा चण्डघण्टा महातपः, मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः, सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी, अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः, सांभवी देवमाता च चिन्तारत्नप्रिया सदा, सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी, अपर्णानेकवर्णा च पाटला पाटलावती, पटाम्बर परिधाना कलमञ्जीररञ्जिनी, अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी, वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता, ब्राह्मी माहेश्वरी चेन्द्री कौमारी वैष्णवी तथा, चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः, विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा, बहुला बहुल प्रेमा सर्ववाहन वाहना, निशुम्भ शुम्भहननी महिषासुरमर्दिनी, मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी, सर्वासुरविनाशा च सर्वदानवघातिनी, सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा, अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी, कुमारी चैककन्या च कैशोरी युवती यतिः, अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा, महोदरी मुक्तकेशी घोररूपा महाबला, अग्निज्वला रौद्रमुखी कालरात्रिस्तपस्विनी, नारायणी भद्रकाली विष्णुमाया जलोदरी, शिवदूती कराली च अनंता परमेश्वरी, कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं, नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तेनमेव च, चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं, पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं, तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि, राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण, विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी। भौमावास्यान्निशामग्रे चन्द्रे शतभिषां गते, विलिख्य प्रपठेत् स्तोत्रं। स भवेत् सम्पदा पदम्। अथ श्री पार्वती पञ्चकी स्तोत्रम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेश शक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथा विदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी मनोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सुभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्पराप्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्थिभावतोषिका सनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवं करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदाग्रता सञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्य ध्येते यत् कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्ता सुदुर्लभम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। सतनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टा महातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः सांभवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बर परिधाना कलमञ्जीररञ्जिनी अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंभ शुंभहननी महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवती यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तेनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकम्। तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी। भौमावास्यान्निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदा पदम्। अथ श्री पार्वती पञ्चकस्तोत्रम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेश शक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथा विदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी मनोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सुभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्पराप्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्थिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवं करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदाग्रता सञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्य ध्येते यत् कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्त कान्ता सुदुर्लभम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। हृषीकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च। नमस्ते भगवान् विष्णु पाहि मां करुणाकर। अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। सत्यनाम प्रवक्ष्यामि शृणुष्व कमलानने। यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी। आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी। पिनाकधारिणी चित्रा चण्डघण्टा महातपः। मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः। सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी। अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः। सांभवी देवमाता च चिन्तारत्नप्रिया सदा। सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी। अपर्णानेकवर्णा च पाटला पाटलावती। पटाम्बर परिधाना कलमञ्जीररञ्जिनी। अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी। वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता। ब्राह्मी माहेश्वरी चेन्द्री कौमारी वैष्णवी तथा। चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः। विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा। बहुला बहुल प्रेमा सर्ववाहन वाहना। निशुंभ शुंभहननी महिषासुरमर्दिनी। मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी। सर्वासुरविनाशा च सर्वदानवघातिनी। सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा। अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी। कुमारी चैककन्या च कैशोरी युवती यतिः। अप्रौढ़ा चैव प्रौढ़ा च वृद्धमाता बलप्रदा। महोदरी मुक्तकेशी घोररूपा महाबला। अग्निज्वला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तेनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी। भौमावास्यान्निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदा पदम्। अथ श्री पार्वती पञ्चकस्तोत्रम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेश शक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथा विदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी मनोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सुभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्पराप्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्थिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवं करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदाग्रता सञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्य ध्येते यत् कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्त कान्ता सुदुर्लभम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च। संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। सत्यनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टा महातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः। सांभवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बर परिधाना कलमञ्जीररञ्जिनी अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहनवाहना निशुम्भ शुम्भहननी महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमये सत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवती यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तेनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी। भौमावास्यान्निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदा पदम्। अथ श्री पार्वती पञ्चकस्तोत्रम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेश शक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथा विदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी मनोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सुभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्पराप्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्थिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवं करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदाग्रता सञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्य ध्येते यत् कुमारिका। दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्त कान्ता सुदुर्लभम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। सत्यनाम प्रवक्ष्यामि शृणुष्व कमलानने। यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी। आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी। पिनाकधारिणी चित्रा चण्डघण्टा महातपः। मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः। सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी। अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः। साम्भवी देवमाता च चिन्तारत्नप्रिया सदा। सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी। अपर्णानेकवर्णा च पाटला पाटलावती। पटाम्बर परिधाना कलमञ्जीररञ्जिनी। अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी। वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता। ब्राह्मी माहेश्वरी चेन्द्री कौमारी वैष्णवी तथा। चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः। विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा। बहुला बहुल प्रेमा सर्ववाहन वाहना। निशुंभ शुंभहननी महिषासुरमर्दिनी। मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी। सर्वासुरविनाशा च सर्वदानवघातिनी। सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा। अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी। कुमारी चैककन्या च कैशोरी युवती यतिः। अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा। महोदरी मुक्तकेशी घोररूपा महाबला। अग्निज्वला रौद्रमुखी कालरात्रिस्तपस्विनी। नारायणी भद्रकाली विष्णुमाया जलोदरी। शिवदूती कराली च अनंता परमेश्वरी। कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं। नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तेनमेव च। चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं। पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं। तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि। राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण। विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी। भौमावास्यान्निशामग्रे चन्द्रे शतभिषां गते। विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदा पदम्। अथ श्री पार्वती पञ्चकस्तोत्रम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी। सुरेश शक्तिवर्धिनी नितान्तकान्तकामिनी। निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी। मनोव्यथा विदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी मनोग्रकान्तभामिनी। प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी। प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी। सदा सुभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका। पिनाकपाणिधारिका गिरीशशृङ्गमालिका। समस्तभक्तपालिका। कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्परा प्रहेलिका विशुद्ध भाव साधिका सुधा सरित प्रवाहिका प्रयत्न पक्ष पोषिका सदार्थी भाव तोषिका सनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभंकरी शिवं करी विभाकरी निशाचरी नभश्चरी धराचरी समस्त सृष्टि संचरी तमोहरी मनोहरी मृगांकमौलि सुंदरी सदाग्रता संचरी शिवं तनोतु पार्वती। पार्वती पंचकं नित्य ध्येते यत् कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुंदरम्। हे गौरी शंकरार्धांगी यथा त्वं शंकरप्रिया तथा मां कुरु कल्याणी कांत कांता सुदुर्लभम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरंधराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। सत्यनाम प्रवक्ष्यामि शृणुष्व कमलानने। यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टा महातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः। सांभवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बरपरिधाना कलमञ्जीररञ्जिनी अमेयविक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंभ शुंभहननी महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवती यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तेनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी। भौमावास्यान्निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदा पदम्। अथ श्री पार्वती पञ्चकस्तोत्रम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेश शक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथा विदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी मनोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सुभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्पराप्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्थिभावतोषिका सनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवं करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदाग्रता सञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्य ध्येते यत् कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्त कान्ता सुदुर्लभम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। सत्यनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टा महातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः। सांभवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बर परिधाना कलमञ्जीररञ्जिनी अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंभ शुंभहननी महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवती यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तेनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या। पठेन्नाम शताष्टकम्। तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी। भौमावास्यान्निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदा पदम्। अथ श्री पार्वती पञ्चकस्तोत्रम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेश शक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथा विदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी मनोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सुभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्पराप्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्थिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवं करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदाग्रता सञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्य ध्येते यत् कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्त कान्ता सुदुर्लभम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च। संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर।